वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च स्वागतं सुस्वागतं व्याहरामि। तो आलोच्य विषयः लघुशब्देन्दुशेखरः। इदं प्रथमं पत्रं भवति। पाठ्यांश नाम तपरः तत्कालस्य इति सूत्रं वृद्धिरादैचि इति सूत्रं च। अत्र एतद् सूत्रद्वयं समाश्रित्य व्याख्यानं प्रचलति। पाठ्यांशस्य मुख्याः अंशाः तपरपदे समासविचारः, अपरसूत्रे अणपदानुवृत्ति विचारः, विभक्ति तकारे तपर सूत्रस्य प्रवृत्त्यभावः, आदेच इति असमस्त पदं तपर करणस्य प्रयोजनं च, संज्ञा-संज्ञे निरूपणं, संज्ञासूत्राणां नियमत्वं विधित्वं च इति। आदौ तपरः तत्कालस्य इति सूत्रम् आश्रित्य चर्चा करिष्यते। भवन्तः जानन्ति तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रेण सवर्णसंज्ञा विधीयते। अणुदित् सूत्रस्य चाप्रत्यय इति सूत्रं सवर्णग्राहकं भवति। अभिधीयमानो अण् सवर्णान् गृह्णाति। यथा इको यणति इति सूत्रे इक् पदेन षट्षष्ठी गृह्यन्ते। ए उ रु लु इति एते वर्णाः स्वसवर्णान् गृह्णन्ति। एवञ्च वृद्धिरादैचि इति सूत्रे आदैच् पदं वर्तते। अभिधीयमानः अदेङ्गुणः इति सूत्रे अदेङ् भवति अभिधीयमान। तथा च आ ऐ औ इति एतेषां सवर्णानामपि वृद्धिसंज्ञा स्यात्। एवञ्च अ ए ओ इति तेषां सवर्णानामपि गुणसंज्ञा प्राप्नुयात्। तेन यथा अकारस्य गुणसंज्ञा भवति तथैव आकारस्यापि गुणसंज्ञा भविष्यति। एवञ्च यथा द्विमात्रिकस्य आकारस्य वृद्धिसंज्ञा भवति तथैव त्रिमात्रिकस्यापि वृद्धिसंज्ञा स्यात्। अतः तद्वारणाय तपरः तत्कालस्य इति सूत्रं पाणिनिना प्रणीतम्। अधुना तपरः तत्कालस्य इति सूत्रस्य अर्थः विविच्यते। अत्र तपरपदेन समासद्वयं भवति। तः परो यस्मात् स तपरः, अत्र बहुव्रीहि समासः। तात्परः तपरः, अत्र पंचमी तत्पुरुषः। तस्य कालः तत्कालः, तस्य काल इव कालो यस्य स तत्कालः। षष्ठी तत्पुरुष गर्भो बहुव्रीहि इति। तस्य तत्कालस्य तपरः इति प्रथमान्तं पदं, तत्कालस्य इति षष्ट्यन्तं पदं। द्विपदात्मकम् इदं सूत्रं। तपरः उच्चार्यमाणः समकालस्य एव संज्ञा स्यात् इति सूत्रार्थः। तपरः तत्कालस्य इति सूत्रम् अणुदित् सूत्रस्य बाधकं भवति। अणुदित् सूत्रात् अणपदम् अनुवर्तते इति केचन प्रतिपादयन्ति। अत्र अनुवर्तनपक्षे तः परो यस्मात्तणः सः तात्परो वा अण् तत्कालस्य बोधकः इति अर्थः सम्पद्यते। तत्काल इत्यस्य सः कालो यस्य इति विग्रहः। अत्र सः इति लक्षणया तपरत्वेन उच्चार्यमाणाधिकरण काल सदृश पर तथा च सह
तपरत्वेन उचार्यमाण वर्णाधिकरण काल सदृशः कालो यस्य वर्णस्य तस्य तपरः। अथ, ईथ, ऊथ, रूथ आदैच इत्यत्र तपरकरणं विहितम्। अदेङ् इत्यादिः बोधकः एकमात्रत्वेन द्विमात्रात्वेन काले सादृश्यं गृह्यते। तथा च ह्रस्वाः तपराः ह्रस्वाणां बोधकाः, दीर्घाः तपराः दीर्घाणां बोधकाः। तपरो अण् तत्कालस्य एव सवर्णस्य बोधकः न अतत्कालस्य इति तपर तत्कालस्य इति सूत्रे नियमयति। तदनन्तरं तपरपदे बहुव्रीहि समासे किं प्रमाणम् एतद् विषये चर्चा करिष्यते। तपरपदे तः परो यस्मात् इति बहुव्रीहि समासः स्वीकृतः। अत्रार्थे प्रमाणं भवति अतो भिस् ऐस् इति पाणिनिसूत्रम्। यदि तात्परः तपरः इति तत्पुरुष समासः स्वीकरिष्यते तदा अतो भिस् ऐस् इति सूत्रे तत्परस्य एव समकालस्य बोधः स्यात्। तथा च तकारात् परस्य भिसः सावर्ण्याभावात् भिन्नकालस्य ग्रहणं न भवति। अतः भिन्नकाल व्यावृत्त्यर्थं क्रियमाणः तपरः अतः इति व्यर्थः स्यात्। अतः सूत्रे तपरकरण सामर्थ्यात् तपरपदे बहुव्रीहि समासो अंगीकृतः। तपरः इत्यत्र तः परो यस्मात् इत्यर्थकल्पेन कल्पनेन अतः इत्यत्र अकारात् परः तकारः श तपरः इति अकारेण भिन्नकालस्य वर्णाय तपरकरणं सार्थकम्। अधुना तपरपदे तत्पुरुष समास स्वीकारे प्रमाणम् उपस्थाप्यते। तात्परः तपरः इति पंचमी तत्पुरुष समास स्वीकारे प्रमाणं सही बहुरोधवर्णस्य इति सूत्रस्थं वर्णग्रहणम्। अत्र अकारेण सर्वासाम् अकार व्यक्तीनां संग्रहाय सूत्रे वर्णग्रहणं कृतं। सही बहुः अकारस्य औकारादिषु भवति अनेन सूत्रेण। बहुव्रीहि समासे तु अवर्णात् परस्य तकारस्य उच्चारणं नास्ति। अतः तपरसूत्रस्य प्रवृत्तिरेव न भवति। तथा च सर्वासाम् अकार व्यक्तीनां संग्रहार्थं सूत्रे कृतं वर्णग्रहणं व्यर्थं स्यात्। अतः वर्णग्रहण सामर्थ्यात् पंचमे तत्पुरुष समासः कल्पितः व्याख्याकारैः। तेन औत्पदेन विद्यमानात् परस्य अकारस्य तपरसूत्रेण समकालस्य बोधः स्यात्। एवं च भिन्नकालस्य आकारस्य प्रतिषेधो भवति। इत्थं सहि बहुरोधवर्णस्य इति सूत्रस्थं वर्णग्रहणं पंचमी तत्पुरुष समास पक्षे प्रमाणं भवति। परन्तु सहि बहुरोधवर्णस्य इति सूत्रे वर्णग्रहणे कृते तु वर्णग्रहण सामर्थ्यात् अत्वावच्छिन्नस्य सर्वस्य ग्रहणं भवति। एवं च तत्पुरुषस्य प्रवृत्तिर्न भवति। तेन उदबोधाम् इत्यत्र उदवाह घटकस्य आकारस्य उदादेशः सिद्धः। उभयविध समासे उदाहरणम् आलोच्यते। बहुव्रीहि उदाहरणम् अतोभिसैचिति। तत्पुरुषस्य उदाहरणं वृद्धिरादैचिति नागेशेन उक्तम्। वृद्धिरादैचिति सूत्रे तपरग्रहणात्
तत्परस्य ऐकारस्य औकारस्य प्लुतग्राहकत्वं न भवति, अनुनासिकस्यापि ग्रहणं न भवति, आकारस्य च स्वस्मिन् न स्वाङ्गे इति नियमेन अणपदेन बोध न भवति। तथा च अणुदित सूत्रस्य अभावात् सवर्णग्राहकत्व विरहेण प्लुताकारस्य प्रसक्तिरेव नास्ति। अतः एतन् न तत्पुरुषस्य उदाहरणम्। वस्तुतः अदेङ्गुणः इति सूत्रे अपि तपरं ग्रहणं कृतम्। अत्र उभय समास पक्षे उदाहरणं स्वीकर्तव्यम्। सूत्रे तपरकरणात् अकार एकार औकाराः न सवर्णग्राहकाः भवन्ति। तपरकरणस्य उदाहरणं बृधिरादैचीति सूत्रं संभवति इति शंका। बृधिरादैचीति सूत्रे तात्परः ऐचीति समुदाय रूपः संज्ञा शब्दः, ऐच न कोऽपि सवर्णः प्रसिद्धः नापि समकालोपि। अतः सूत्रविदम् उदाहरणं भवितुम् अर्हति इति शंका उदेति। अत्र समाधानम्। वस्तुतः सूत्रे आतित्यत्र तपरकरण सामर्थ्यात् भाष्य प्रामाण्यात् च तात्परः शब्दः स्वबुद्ध्य समकाल ग्राहकः इति कल्पनेन दोष नास्ति। तदुक्तं वृद्धि संज्ञा सूत्र भाष्ये इदं तर्हि प्रयोजनम् आन्तयतः त्रिमात्र चतुर्मात्रा मा भूत् खट्वा इन्द्रः इति। ऐचीति वृद्धि संज्ञा स्वसमकालस्य बोधिका भवति। अधुना तपरस्तत्कालस्य इति सूत्रं विध्यर्थम् इति विषये चर्चा करिष्यते। तपर सूत्रे अणुदित सवर्णस्य चा प्रत्यय इति सूत्रं नानुवर्तते इति केषाञ्चित् मतम्। अणपदस्य अनुवृत्त्यभावे अणभिन्ने अणुदित सूत्रं न प्रवर्तते। अतः यत्र तपर निर्देशः क्रियते तत्र उदात्त अनुदात्त स्वरितानाम् अनुनासिक अनुनासिक भेदेन षड्विधानां बोधनाय तपर सूत्रस्य अप्राप्त प्रापकत्वेन विध्यर्थम्। अन्यथा षड्विधेषु एकविध एव उच्चारितो अकार गृह्यते। अनेन अनुमीयते सर्वत्र वर्णः सवर्णस्य बोधक भवति, किन्तु तपरग्रहणेन सवर्णग्रहणं न क्रियेत। अतः अदेङ्गुणः इत्यनेन अ ए ओ इति येषां गुणसंज्ञा विधीयते। गुणानां भेदकत्वम् इति पक्षे तपरस्तत्कालस्य इति सूत्रस्य विध्यर्थकथनं समुचितम्। अभेदकत्वपक्षे तु तपरसूत्रस्य विध्यर्थत्वं न समीचीनं, यतः अत्र पक्षे उदात्तत्व अनुनासिकत्वादि भेदो नास्ति। तपरसूत्रे अणपदस्य अनुवृत्ति विषये विचारः करिष्यते। तपरसूत्रं प्रति अणुदित सूत्रात् अणपदम् अनुवर्तते इति एकं मतम्, नानुवर्तते इति अपरं मतम्। अनुवृत्तिपक्षे वर्णसमाम्नाये पठितेषु अणादिवर्णेषु तपरसूत्रं प्रवर्तेत, किन्तु आ ई उ इत्यादिषु वर्णेषु तपरसूत्रं न प्रवर्तेत। अणपदस्य अनुवृत्ति अभावपक्षे उभयविधेषु वर्णसमाम्नाये पठितेषु तदितरेषु च अणबोध्यवर्णेषु तपरग्रहणेषु तपरसूत्रं प्रवर्तेत। काशिकाकारः अनुवृत्तिपक्षं समाश्रित्य तपरसूत्रस्य
विधिसूत्रत्वम् अंगीकरोति। तात्पर्येण ऐच् शब्देन बोध्यत्वस्य प्लुतादौ अपि सत्त्वेन अणपदानुवृत्तिपक्षे तत्समकालस्यापि ग्रहणं प्रसज्येत इति उक्तम्। परन्तु एतत् मतं न समीचीनम्। वस्तुतः बोध्यत्वम् इह साक्षात् विवक्षितम्। अत्र बाध्यबाधक भाव विचारः उपस्थाप्यते। विरोधे बाध्यबाधक भावः स्वीक्रियते। प्रकृते तु षड्विध बोधेन साकं द्वादशविधस्य अष्टादश विधस्य च बोधः न विरुध्यते। अष्टादश भेदस्य बोधात् परम् अपि षड्विधस्य बोधः संभवति। वस्तुतः संख्यायां पृथक् व्यवहारः उपपद्यते। वृद्धिरादैचित्यत्र अनणि तपरस्य चारितार्थ्यम् अस्ति। ऐच् पदे अणुदित सूत्रेण सवर्णग्रहणात् द्वादशः वर्णाः ए इत्यस्य एवं ओ इत्यस्य द्वादश वर्णाः गृह्यन्ते। परन्तु तपरसूत्रेण समकालबोधकद्वारा षण्णामेव बोधः प्राप्तः। एकत्र परस्पर विरुद्ध षट्त्व द्वादशत्व अष्टादशत्व आदि संख्यानां व्यवहारो न जायते। विरोधस्य जायमानत्वात् परेण तपरसूत्रेण अणुदित सूत्रस्य बाधात् तपरस्थले भिन्नकालग्रहणं न भवति। तपरस्तत्कालस्य इति सूत्रम् अणुदित सूत्रस्य च प्रत्ययः इति सूत्रात् परं वर्तते अष्टाध्याय्याम्। अतः विप्रतिषेधे परं कार्यम् इति परिभाषया तपरसूत्रम् अणुदित सूत्रस्य बाधकं भवति। गुणानाम् अभेदकत्वपक्षे तु तपरसूत्रस्य अपवादत्वात् अणुदित सूत्रं बाधते। निरवकाश विधिः अपवादः। अभेदकत्वपक्षे आत् ऐच् इत्यत्र तपरसूत्रं विनापि समकालस्य बोधकत्वात् परसूत्रस्य निरवकाशता स्पष्टा भवति। अधुना समुदायस्य संज्ञात्वम् अवधेय वा इति निरूपयिष्यते। तपर इत्यत्र तद्गुण संविज्ञान बहुब्रीहि अभ्युपगम्यते। तथा च तकार विशिष्टस्य अतित्यस्य समकालबोधकत्वेन संज्ञात्वं सुलभम्। अतः समुदायात् विभक्तिः उत्पद्यते। तथा च अतिथि समुदायस्य समकालत्वम् अप्रसिद्धम्। अतः सूत्रम् अनर्थकं स्यात् इति शंका उदेति। वस्तुतः षष्ठ्यर्थे बहुव्रीहि समासस्य अभावात् पंचम्यर्थे बहुव्रीहि स्वीक्रियते। अतः समुदायस्य संज्ञात्वं न भवति, किन्तु अवधेः संज्ञात्वं युक्तम् इति नागेशेन सिद्धान्तितम्। अवधि अवधि मतोः साजात्वेन वर्णस्य एव संज्ञात्वं स्वीक्रियते। परन्तु यस्मात् गृह्यते तस्य अवधिमतः जस्य परत्वं गृह्यते तस्य च वर्णस्य एव ग्रहणं भवति। एतत् सादृश्यात् संज्ञापि वर्णस्य एव भवति। ततः वर्णस्य संज्ञात्व स्वीकारे विभक्ति उत्पत्ति प्रकारः प्रदर्श्यते। यदि वर्णस्य संज्ञात्वं स्वीकरिष्यते तर्हि समुदायो अनर्थकः स्यात्। अर्थवत्वाभावात् प्रातिपदिक संज्ञा न सिद्ध्यति। प्रातिपदिकत्वाभावे समुदायात् विभक्तिः नोत्पद्यते इति शंका जागर्ति। वस्तुतः
वर्णस्य संज्ञात्वेपि सौत्रत्वात् विशिष्टात् विभक्ति उत्पत्ति स्वीकरणे न दोषः। समकालस्य एव इत्यत्र एव पद उपादानस्य संगतिः विचार्यते। सिद्धांत कौमुद्यां तपरसूत्रस्य वृत्तौ तपरः उचार्यमाणः समकालस्य एव संज्ञा स्यात् इति लिखितम् अस्ति, किन्तु विधिसूत्र स्वीकारे तपरसूत्रे एव पदो उपादानम् असंगतम् इति शंका आगच्छति। अतएव नियमपक्षे एव पद उपादानं संगतं स्यात्। वस्तुतः अत्र एवकारः परत्वात् प्राप्तस्य बाध्यबाधक भावस्य अनुवादकः इत्यर्थः इति नागेशेन प्रतिपादितम्। जातिपक्षे तपरसूत्रस्य नियमार्थत्वं प्रदर्श्यते। जातिपक्षाश्रयणे तु सर्वत्र तत्तत् जात्यावच्छिन्नानां सर्वासां व्यक्तीनां ग्रहणं भवति। तथा च समकालस्यापि ग्रहणं स्वतः सिद्धम्। अतः तपरसूत्रं नियमयति यत् तपरस्य सवर्णस्य बोधकः चेत् तर्हि समकालस्य एव इति। जातिपक्षे अणुदितसूत्रेण अणग्रहणाभावेन बाध्यशास्त्रस्य प्रवृत्तिः न भवति। अतः सर्वासां व्यक्तीनां ग्रहणं भवत्येव। तथा च सिद्धे सति आरभ्यमाणो विधिः नियमाय प्रकल्पते इति न्यायेन समकालस्य एव बोधनाय नियमार्थं तपरसूत्रम्। गुणानाम् अभेदकत्वपक्षे जातिपक्षे च तपरः तत्कालस्य इति सूत्रं नियमसूत्रम्। अधुना विभक्ति संबंधी तकारे तपरसूत्रस्य प्रवृत्त्यभावः प्रदर्श्यते। विभक्ति संबंधी तकारम् आश्रित्य तपरसूत्रं न प्रवर्तते इति नागेशेन प्रतिपादितम्। अत्रार्थे उपसर्गादृति धातौ इति सूत्रे तपरकरणं प्रमाणम्। उपसर्गात् इति पंचम्यन्तं पदम् अत्र इति विभक्तिस्थस्य तपरकरस्य ऋकारस्य विद्यमानत्वात् तपरसूत्रं प्रवर्तते। तेन सवर्ण समकालबोधककालेन ऋकारोपि समकालं गृह्णाति। तदर्थं पुनः ऋति इत्यत्र तपरकरणं व्यर्थं स्यात्। अत्र तपरकरणं व्यर्थीभूय ज्ञापयति यत् विभक्ति तकारात् परत्वमादाय तपरसूत्रं न प्रवर्तते। अतः तपरसूत्रस्य प्रवृत्तौ ऋकारेण ऋकारस्यापि ग्रहणार्थं तत्र तपरोच्चारणं सफलं भवति। तदनन्तरं विभक्ति तकारे तपरसूत्रस्य अप्रवृत्तौ प्रयोजनम् उपस्थाप्यते। विभक्ति तकारे तपरसूत्रस्य प्रवृत्त्यभावे प्रयोजनं भवति। आद्गुणः इत्यत्र अपदेन अवर्णमात्रस्य ग्रहणम् इति। यदि आत् इत्यत्र श्रूयमाण विभक्ति तकारेण तपरसूत्रं प्रवर्तेत तदा तः परो यस्मात् इति अर्थे अकारः तपरः तस्य समकालस्य एव बोधः स्यात्। आत् इत्यत्र दीर्घाकारस्य उच्चारणात् स्वसमकालबोधकस्य दीर्घस्य एव ग्रहणं स्यात्। तथा च रमायसः रमेशः इत्यत्रैव गुणः भवति, परन्तु उप इन्द्रः उपेन्द्रः इत्यत्र ह्रस्वत्वात् गुणो न स्यात्। अतः विभक्ति तकारे तपरसूत्रस्य प्रवृत्ति न भवति इति सिद्धान्तः। तदनन्तरं रुदोरपः इत्यत्र तपरसूत्रस्य प्रवृत्ति अभावः निर्णीयते। रुदोरपः इति पाणिनिसूत्रं वर्तते। रुदन्तात् उवर्णान्तात् च धातोः
अप्रत्ययो भवति इति सूत्रार्थः। रुत् उ इति अनयोः समाहार द्वन्द्व समासः। अत्र सूत्रे उकारस्यापि तत्परत्वेन स्वसमकालस्य एव बोधकत्वात् दीर्घ इकारान्तात् लू धातोः अप्रत्ययः न स्यात् एवं च लभः पवः इत्यादि रूपं न सिद्ध्येत इति शंका उदेति। वस्तुतः यम शंका न करणीया, यतोहि अत्र रुद दकारो वर्तते न तु तकारः। अत्र सूत्रे दकारान्तस्य पाठः न तु तकारान्तस्य। अतः तपराभावात् तपरसूत्रं न प्रवर्तते। अत्र तपरकरणस्य किमपि प्रयोजनं नास्ति। दीर्घस्य ऋकारस्य अणुत्वाभावात् अणुदित सूत्रं न प्रवर्तेत। अतः सवर्णग्रहणस्य प्रसक्तिरेव नास्ति। अत्र दकारः उच्चारणार्थः मुखसुखार्थो वा। रुदोरप् सूत्रे दकारस्य ग्रहणाभावे रु उ इत्यत्र यणादेशे ऋकारस्य श्रवणं न स्यात्। अतः असंदेहार्थं दकारस्य उच्चारणं कृतं पाणिनिना। रुदोरप् इति सूत्रे धकारस्थानिकः दकारः इत्यपि नागेशेन प्रदर्शितः। तपरसूत्रे दकारोपि प्रश्लिष्टः इति तित्स्वरिते भाष्ये उक्तं। तेन रुदोरप् इति सूत्रे तपरसूत्रस्य प्रवृत्तिर्भवति इति शंका उदेति। वस्तुतः दकार प्रश्लेष पक्षे रुदोरप् सूत्रे धकारस्थानिको दकारः स्वीकरणीयः एवं च जस्त्वेन धकारस्य दकारादेशः संजातः। अतः दकार तकारयोः उभयोः अभावात् तपरसूत्रं न प्रवर्तते। इत्थं तत्र सूत्रार्थः उपस्थापितः। अधुना पाठ्यांश संग्रह उपस्थाप्यते। तपरः तत्कालस्य इति संज्ञासूत्रम्। तपरपदे समासद्वयं स्वीक्रियते। तात्परः तपरः पंचमी तत्पुरुषः, तः परो यस्मात् इति बहुव्रीहि समासः। बहुव्रीहि समास पक्षे अतोभिस् ऐसि इति सूत्रं प्रमाणम्। तत्पुरुष समास पक्षे सहि बहु रोदवर्णस्य इति सूत्रे वर्णग्रहणं प्रमाणम्। तत्कालस्य इत्यत्र तत्पदस्य तदुत्तरकाल सदृशे लक्षणा। तस्य काल इवो कालो यस्य स तत्कालः इति बहुव्रीहि समासः। तपरः तत्कालस्य इति सूत्रं विध्यर्थं नियमार्थं च। अणुदित सूत्रात् तपर सूत्रं प्रति अणपदम् अनुवर्तते इति केषाञ्चित् मतं नानुवर्तते इति काशिकाकार नागेशादयः प्रतिपादयन्ति। वर्णस्य संज्ञत्वे सौत्रत्वात् समुदायात् विभक्तिः उत्पद्यते। विभक्ति तकारे तपर सूत्रं न प्रवर्तते। अधुना यत् द्वितीयं सूत्रं वृद्धिरादैचेति तस्य सूत्रस्य व्याख्यानम् उपस्थाप्यते। भवन्तः जानन्ति लघ्वर्थं हि संज्ञाकरणम् इति भाष्यवचनेन शास्त्रे लोके च लाघवार्थं संज्ञाः क्रियन्ते। अर्धमात्रालाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति उक्तिरपि व्याकरणशास्त्रस्य लाघव प्रवृत्तिं ध्वनयति। व्याकरणशास्त्रस्य ज्ञानं यथा सरलया पद्धत्या लाघवेन च भवेत् तदर्थं बहूनां शब्दानाम् अर्थानां च कृते विभिन्नानां संज्ञाशब्दानां प्रयोगः कृतः पाणिनिना। पारिभाषिक शब्दानाम् अर्थबोधाय संज्ञासूत्राणि प्रणीतानि पाणिनिना। पारिभाषिकी संज्ञा द्विधा भवति, अकृत्रिमा अकृत्रिमा च। वृद्धिरादैचीति सूत्रेण वृद्धि संज्ञा विहिता, एषा कृत्रिमा संज्ञा भवति। विचित्रा सूत्रस्य कृतेः पाणिनिः भवति। संज्ञा सूत्रे संज्ञा संज्ञे निर्देशार्थं नास्ति कोऽपि विशेष नियमः। अतः
आचार्यस्य व्यवहारात् व्याख्यानात् च संज्ञा सिद्धिर्भवति। भाष्यकारेण संज्ञा संज्ञे नियमनाय तत्र कश्चन नियमः अपि प्रदर्शितः। अतः आचार्यस्य व्यवहारात् व्याख्यानात् च संज्ञा सिद्धिर्भवति इति निष्कर्षः। अधुना सूत्रार्थः प्रदर्श्यते। दीक्षितेन द्विपदात्मकं सूत्रमिदम् इति उक्तम्। आच्च ऐच्च इति विग्रहे समाहार द्वंद्व समासे आदैचिति वृद्धिः प्रथमान्तं पदम् आदैच प्रथमान्तं पदम् आदैच वृद्धि संज्ञः स्यात् इति सूत्रार्थः। आदैचम् उद्दिश्य वृद्धि संज्ञा विधीयते अनेन सूत्रेण। आत्पदबोध्याः षडाकाराः ऐच्पदबोध्यौ एकार औकारौ च द्विमात्रिकाः संज्ञिनो बोध्याः। अधुना आदैचिति असमस्तपदम् इत्यस्मिन् विषये विचारः क्रियते। नागेशमते वृद्धिरादैचि सूत्रे पदत्रयम् अस्ति। यथा वृद्धिः आत् ऐचिति अर्थात आदैच पदे समास अभावः प्रदर्शितः नागेशेन। दीक्षितेन आदैचिति समस्तपदम् उक्तम् नागेशेन आदैचिति असमस्तपदम् इति प्रतिपादितम्। यदि आच्च ऐच्च इति विग्रहे समाहार द्वंद्व समासः क्रियते तर्हि द्वंद्वात् चुदसहन्तात् टच् इति सूत्रेण चकारान्तत्वात् समासान्तः टच् प्रत्ययः प्रसज्यते। टच् प्रत्यये आदैचिति अकारान्तत्वात् आदैचम् इति प्रयोगः प्राप्नोति। समासान्त प्रत्ययानाम् अनित्यत्व कल्पने गौरवं स्यात्। इतरेतर योग द्वंद्व समासे तु टच् प्रत्ययस्य प्रवृत्तिर्न भवति परन्तु द्विवचनान्त निर्देशः करणीयः आसीत्। अतः आदैचिति पृथक् पदं स्वीकृतं नागेशेन। वृद्धिरादैचि सूत्रे तपरकरणस्य फलम् उपस्थाप्यते। आदैच सूत्रे तपरकरणं कृतं सूत्रकृता। तपर सूत्रे तपरपदे द्विविधः समासः प्रदर्शितः इतः पूर्वं मया। अतः आत् इति तपरः ऐचिति तपरश्च आकारस्य अण प्रत्याहाराभाव प्रत्याहारे पाठाभावात् अणुदित सूत्रं न प्रवर्तते। यतोहि अण प्रत्याहारे आकारस्य पाठः नास्ति। तथा च सवर्णग्रहणाभावात् स्वतः प्लुतस्य आकारस्य बोधः न भवति। एवं च गुणानां भेदकत्वाभावात् आकारेण षड्विधानाम् उदात्त अनुनासिकादीनां ग्रहणं भवति। अतः तपरकरणं विनापि लक्ष्य सिद्धि स्यात्। अतएव तपरकरणम् असंदेहार्थतया पूर्वार्थम सूत्रे तकाराभावे आकारस्य ऐचासः वृद्धौ आकारो न श्रूयेत अतः संदेहः स्यात्। ऐ औ इति अनयोः वर्णसमाम्नाये स्वरूपेण पाठात् अण प्रत्याहारे तयोः ग्रहणात् अणुदित सूत्रं प्रवर्तते। अतः सवर्णग्रहणात् प्लुतस्यापि ऐकारस्य प्लुतस्यापि औकारस्य ग्रहणं स्यात्। ऐचः इत्यत्रापि तपर निर्देशो अस्ति। यत्र यदि तपर ग्रहणं न स्यात् तदा कृष्ण औत्कण्ठ्यं गंगा ऊघ इत्यादौ वृद्धौ त्रिमात्रिकस्य प्लुतस्य ऐकारस्य औकारस्य च प्राप्तिर्भविष्यति। तद्वारणाय तपरोच्चारणम् आवश्यकम्। अतः
असंदेयार्थतया पूर्वार्थम प्लुतवारणाय परार्थम तपोरोच्चारणम आवश्यकम इति नागेशेन प्रदर्शितम। अधुना गुणाः अभेदकाः इति पक्षः भाष्यसम्मतः इति विचार्यते। गुणानां भेदकत्वपक्षे उदात्तत्व अनुनासिकत्वादीनां समकालानां ग्रहणं न प्राप्नोति। अतः आतिथि पूर्वार्थमपि तपरकरणस्य प्रयोजनम् अस्ति। तपरकरणद्वारा एव आग्रहणेन षण्णां ग्रहणं भविष्यति। अतः तपरकरणम् असंदेयार्थतया पूर्वार्थम् इति यदुक्तं तन्न समीचीनम् इति शंका उदेति। वस्तुतः अस्ति दधि सख्स्थि अक्षणाम् उदात्तः इति सूत्रेण अनंगादेशो भवति। अनंगः अकारेण उदात्तस्य लाभे पुनः सूत्रेण उदात्त विधानं व्यर्थं स्यात्। अत्र उदात्त ग्रहण सामर्थ्यात् सूत्रे गुणानाम् अभेदकत्व पक्षः ज्ञापितो भाष्ये साधितो। बृधिरादैचीति सूत्रे यत्र विशेषाभावात् गुणानाम् अभेदकत्वं स्वीकृतं तथा च अभेदकत्वात् समकाल सवर्णानां प्राप्तौ तपरकरणं पूर्वार्थतया न सफलम्। अतः असंदेयार्थतया पूर्वार्थम् इति नागेशेन समाहितम्। ततः अत्र सूत्रे वृद्धि शब्द स्वरूपपरकः इति विचार्यते। अत्र सूत्रे वृद्धि शब्दः स्वरूपपरः न तु अर्थपरः। अत्र वृद्धि पदस्य अर्थो न विवक्षितः यतः अर्थपरत्वे शक्तिग्रहाभावात् अर्थपरत्वं वक्तुं न शक्यते। अधुना पदपदार्थयोः तादात्म्यम् उपस्थाप्यते। वैयाकरणाः शब्दार्थयोः तादात्म्यं स्वीकुर्वन्ति। अतः वृद्धिपद अभिन्नः आदेशः इति वाक्यार्थबोधो जायते। समान विभक्त्योः अभेदान्वय इति नियमो वर्तते। अत्र वृद्धिपदस्य स्वीय अर्थेन आकारेण ऐकारेण औकारेण सह अभेदान्वयः स्यात्। परन्तु पदपदार्थयोः स्वरूपेण भेदात् कथम अभेदान्वयः इति प्रश्नः समुदेति। वस्तुतः पदपदार्थयोः तादात्म्यस्य भेदसंष्टोः अभेदस्य स्वीकारेण अभेदान्वयः सुलभः इति वैयाकरणैः प्रतिपादितम्। नेक्स्ट, वैयाकरणैः पदपदार्थयोः तादात्म्यं स्वीकृतम्, अतएव अत्र न दोषः इति तेषाम् अभिमतम्। किन्तु अत्र प्रश्नः आगच्छति, शब्दार्थयोः अभेदात् गूढशब्द उच्चारणे मुखे मधुरास्वादः स्यात् इति शंका। अतः तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वं तादात्म्यम् इति तादात्म्यस्य स्वरूपं नागेशेन प्रतिपादितम्। अर्थात शब्दः भिन्नः अर्थस्तु भिन्नः परन्तु शब्दार्थयोः अभेदेन प्रतीतिर्भवति। शब्दः वास्तविकः अर्थस्तु आरोपितः। अतः गूढशब्द उच्चारणे मुखे माधुर्यं न स्यात्। तथा च रामेति द्व्यक्षरं नाम मानभङ्गः पिनाकिनः इत्यादौ पदपदार्थयोः अभेदः प्रतीयते। एवं च पदपदार्थयोः तादात्म्यम् अनुभवसिद्धम्। अधुना सूत्रे संज्ञा संज्ञे भाव निरूप्यते। संज्ञा सूत्रे संज्ञा संज्ञी च वर्तेते। अतः वृद्धिरादैचि सूत्रे कस्संज्ञे का च संज्ञा इति प्रश्ने वृद्धिपदस्य संज्ञात्वं प्रतिपादितं नागेशेन। पूर्वोच्चारितः संज्ञे परोच्चारिता संज्ञा इति भाष्ये उक्तम्। अनेन भाष्यवचनेन वृद्धिशब्दस्य पूर्वोच्चारितत्वात् संज्ञात्वं न प्राप्नोति। अतः कथं तस्य संज्ञात्वम् इति प्रश्नः आगच्छति। व्याख्यानात् ज्ञातव्यं
इति नागेशेन समाहितम्। अर्थात एकस्य वृद्धिपदस्य आ ऐ औ इति संज्ञात्रयकरणेन प्रयोजनाभावात् गौरवात् च वृद्धिपदम् एव संज्ञापरम् आदैचिति संज्ञिपरम् उद्देश्यं प्रथमं वाच्यम् इति रीत्या वृद्धेः पूर्वप्रयोग यद्यपि न युक्तः तथापि वृद्धिपदस्य विधेयत्वेपि पूर्वपाठो मंगलार्थः। वृद्धिरादैचीति सूत्रम् अष्टाध्याय्याः प्रथमं सूत्रम् अतः मंगलार्थं वृद्धि शब्दः आदितः प्रयुक्तः एवं च एतद् एवं आचार्यस्य मंगलार्थं मृष्यताम् इति भाष्योक्त्या एतद् सिद्धं भवति। विधेयस्य प्रथमं प्रयोगेपि दोषाभावः इति निर्णीयते। अप्रुक्त एकाल प्रत्यय इति अप्रुक्त संज्ञा विधायकं सूत्रं पाणिनिना प्रणीतम्। अत्र सूत्रे विधेयस्य अप्रुक्तस्य कथं पूर्व प्रयोगः कृतः पाणिनिना, परन्तु अत्र अप्रुक्त शब्दः न मंगलार्थः। पूर्वोक्त नियमस्य उल्लंघनं कथं कृतम् इति शंका उदेति। वस्तुतः पूर्व पाठे कश्चन एवंविधः नियमः नास्ति एवं च विधेयस्य पूर्वं प्रयोगे असाधुत्वं भवति इति एतादृश भ्रमवारणाय विधेयस्य अप्रुक्तपदस्य पूर्वप्रयोगः कृतः पाणिनिना इति भाष्ये स्पष्टं। तथा च उद्देश्यस्य प्रथम प्रयोगे औचित्यमात्रं बोधितं न तु असाधुत्वम्। अधुना संज्ञासूत्राणां नियमत्वं प्रतिपाद्यते। सर्वे शब्दाः सर्वेषाम् अर्थानां वाचकः इत्यर्थकेन सर्वे सर्वार्थवाचकः इति न्यायो वर्तते। तेन वृद्धिशब्दोऽपि सर्वेषु अर्थेषु वाचको भवति। तथा आकार ऐकार औकारेषु अर्थेषु वृद्धिशब्दो वाचकः प्राप्तः। अतः अन्येषाम् अर्थानां वृद्धिशब्देन ग्रहणं मास्तु व्याकरणशास्त्रेण इति एतदर्थं नियमार्थम् इदं सूत्रम्। संकेत ग्राहके संज्ञासूत्रे कृते च तत् संकेत ज्ञान रूप प्रकरण बलात् प्राकरणिकस्य एव ग्रहणं नान्यस्य इति अप्राकरणिकस्य व्यावृतौ फलितं नियमम् आदाय संज्ञासूत्रे नियमत्व व्यवहारः। भर्तृहरिणापि संज्ञासूत्रेषु नियमत्व व्यवहारः प्रदर्शितः। तदुक्तं व्यवहाराय नियमः संज्ञायाः संगिनी क्वचित्। संज्ञासूत्राणां विधित्वम् अपि विचार्यते। सर्वशब्दानां सर्वार्थवाचकत्वेपि संकेतज्ञानाभावे अर्थबोधो नैव भवति। यतः शब्दबोधे संकेतज्ञानस्य हेतुत्वं स्वीक्रियते। अतः अर्थबोधाय संकेतज्ञानम् आवश्यकम्। कोशाप्तवाक्य व्यवहारादिना संकेतज्ञानं जायते। संकेतज्ञानम् अजानतः पुरुषस्य अर्थबोधो न स्यात्। सर्वेषां शब्दानां सर्वस्मिन् अर्थे संकेतयितुं न शक्यते। संकेतज्ञानस्य अभावेन सर्वबोध असम्भवात्। अज्ञातस्य अर्थस्य एव ज्ञापकत्वेन वृद्धिरादैचित्यादि संज्ञासूत्राणां विधित्वमेव। किंच सर्वे सर्वार्थवाचकाः इति न्यायः योगिनां कृते न तु अस्मादृशां कृते। यतः सर्वशब्दानाम् अर्थानां च विशिष्य ज्ञानम् अस्माकं नास्ति। व्याकरणं प्रधानतया योगिनां कृते न भवति। यतो हि व्याकरणं विनापि योगिनां साधु असाधु विवेक ज्ञानं संभवति। व्याकरण शास्त्रे तु अस्मदुद्देश्येन एव प्रणीतं। वस्तुतः एतादृशं सर्वार्थ ज्ञानं न बोधोपयोगी नापि प्रक्रिया निर्वाहकम्। संज्ञा शब्दानां जादृच्छा शब्दत्वेन व्यवहार इति विषये विचारः उपस्थाप्यते। वृद्धि शब्दस्य आदैचर्थे एव शक्तिग्राहकस्य शास्त्रस्य वृद्धिरादैचिति संज्ञासूत्रकरणे भगवतः पाणिनेः इच्छैव नियामिका स्व इच्छया एव संज्ञा क्रियते। येषां संज्ञा शब्दानां जादृच्छा शब्दत्वेन व्यवहारो दृश्यते। एवं च
आसाम संज्ञानाम व्याकरणेन व्युत्पादनाभावेपि शिष्टानाम प्रयोगात् साधुत्वम संज्ञासु अनित्यत्व व्यवहारः इति विचारः करिष्यते। वैयाकरणमते बोधजनकता शक्तिः नित्या, अतः संज्ञासु आधुनिकत्व व्यवहारः कथं भवति इति प्रश्नः आयाति। वस्तुतः वृद्ध्यादिपद संकेत ज्ञानात् पूर्वं वृद्ध्यादिपदे आदैच बोधजनकत्व अज्ञानात् संज्ञासु अनित्यत्व व्यवहारः। संज्ञानाम् अनित्यत्व व्यवहारात् एव यथास्थानं तस्याः संज्ञायाः करणेन तद् ज्ञान करण प्रकरण ज्ञानेन प्राकरणिकस्य एव अर्थस्य प्रतीतिः भवति। एवं च अन्यस्य अप्राकरणिकस्य प्रतीतिर्न भवति। एवं मूलिका कृत्रिमा कृत्रिमयोः कृत्रिमकार्य संप्रत्यये इति एषा परिभाषा संख्या संज्ञा सूत्रे भाष्ये उक्ता। अन्यथा संज्ञायाः नित्यत्वात् अकृत्रिमात् एव स्यात्। संज्ञा सूत्रेण तदर्थस्य वाचकत्वं बुध्यते, अनेन वाचकत्वं नोत्पद्यते। अतः शब्दार्थयोः न नित्यता हानिः। कार्यकालपक्षे तपरत्वं स्पष्टार्थम् इति शंका। कार्यकालपक्षे यत्र वृद्धिपदं श्रूयते तत्र आदैचिति उपतिष्ठति इति अर्थः स्यात्। आदैच पद अभिन्ना वृद्धिर्भवति इति पदैकवाक्यतया बोधः भवति। एवं च ऐचः विधीयमानत्वात् अणुदित सूत्रस्य प्रवृत्त्या सवर्णग्रहणं न प्राप्नोति। तथा च मात्रस्य प्लुतस्य ऐकारस्य औकारस्य च प्राप्तिरेव नास्ति। अतः तद्वारणाय तपरकरणम् अनावश्यकं परार्थतया इति केनचित् शंका उपस्थापिता। एवं च परार्थतया तपरत्वं स्पष्टार्थम् एव